संसारेऽस्मिन् महाघोरे जन्मरोगभयाकुले अयमेकः महाभागः पूज्यते यदधोक्षजः। अयं श्लोकः कृष्णामृतमहार्णवे भगवता आनन्दतीर्थेन उद्धृतः श्रूयते। सत्यमिदम् अयं संसारः महाघोरः। जन्मनः मरणस्य नैकविधैः भयैः ग्रस्तमिदम्। संसारेऽस्मिन् वर्तमानाः सर्वेपि जीवाः, देवाः, ऋषयः, पितरः, चक्रवर्तिनः, मनुष्याः, दैत्याः, पिशाचाः, प्राणिनः, पक्षिणः, एवं रीत्या सर्वेपि एकप्रकारकं बहुप्रकारकं वा भयम् अनुभवन्तः दृश्यन्ते। परन्तु अस्मिन् महाघोरे जीवने कश्चन महान् भागोऽपि वर्तते, महददृष्टमपि वर्तते। तदेव अधोक्षजस्य पूजा। पूज्यते यत् अधोक्षजः। अधोक्षजः पूज्यते। अधोक्षजस्य पूजा येन केन रूपेण अस्मिन् लोके प्रवर्तते। यदि अयं महाभागः इदं महद्भाग्यं नैव अवर्तिष्यत तर्हि जीवनमिदम् इतोप्यतिशयरूपेण दुःखग्रस्तं भयग्रस्तं च अभविष्यत्। केवलं भगवतः पूजारूपेण महाकार्येण सर्वाणि भयानि सर्वाणि दुःखानि च परिह्रियन्ते अथवा विस्म्रियन्ते तात्कालिकरूपेण। कृतयुगं, द्वापरयुगं, त्रेतायुगं, कलियुगं यत्किमपि युगं भवतु, तस्मिन् युगे विशेषतः कलियुगे यत्किमपि महद्दुःखं भवतु, तन्मध्ये महान् कश्चन अवकाशः महता भाग्येन पूर्वजन्मार्जितेन सम्प्राप्तः। योऽयम् अवकाशः भगवत्पूजारूपः। पूज्यते यदधोक्षजः इति अत्र पुराणकर्ता कर्मणि प्रयोगं प्रायुङ्क्त। यदि सः कर्तरिप्रयोगमेव प्रायोक्ष्यत तर्हि सः पूजयति कश्चन, सा वा पूजयति काचन अन्या, त्वं वा पूजयसि, यूयं वा पूजयथ इति कर्तरिप्रयोगे वर्तमानस्य पूजधातोः कर्तृपदस्य अध्याहारोऽपि अभविष्यत्। तथा च कर्तरिप्रयोगे वर्तमानेन पूजक्रियापदेन तदनुसारितया अध्याहृतेन कर्तृपदेन च यः कश्चन पूजयति तस्य भाग्यमिदम्। या काचन अन्या पूजयति तस्या एव महद्भाग्यमिदम्। पूजयसि यदि त्वं तर्हि तव भाग्यम्, यद्यहं पूजयामि ममेदं भाग्यम् इत्यर्थः अभविष्यत्। परन्तु पूज्यते इति कर्मणि प्रयोगे प्रयुक्तेन क्रियापदेन
तेन ताभ्यां तैः पूज्यते त्वया युवाभ्यां युष्माभिः पूज्यते मया आवाभ्याम् अस्माभिः पूज्यते इति प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष रूपाणां सर्वेषामपि पुरुषाणाम् अनुसारितया सर्वाण्यपि कर्तृपदानि अध्याहर्तुं शक्यन्ते। अतः पूज्यते इति कर्मणि प्रयोगे प्रयुक्तम् इदं क्रियापदं सर्वेषामपि साधकानाम् अन्वितं भवति। चतुर्मुखो ब्रह्मा भगवन्तं पूजयति सर्वानपि गुणान् ज्ञात्वा गुणैः सर्वैरुपास्योऽसौ ब्रह्मणा परमेश्वरः। अन्यैर्यथाक्रमं चैव अन्ये देवाः यथाक्रमम् अल्पैः गुणैः भगवन्तं पूजयितुं प्रभवन्ते। क्रमशः मानुषोत्तरम् अल्पैः गुणैरेव भगवान् उपास्यते। तथापि पूजा तु प्रवर्तते एव, तदेव सर्वेषाम् अस्माकं भाग्यम्। पवित्रेषु क्षेत्रेषु भगवान् शिरा काष्ठलोहादि रूपेण पूज्यते। तत्र भगवतः मूर्तिस्तु पूजकैः गर्भगृहे पूज्यते। न पूज्यते अस्माभिः, परन्तु दृश्यते खलु भगवतः दर्शनमपि पूजा एव। तदस्माकं महद्भाग्यम्। केचन जनाः द्रव्ययज्ञैः भगवन्तं पूजयन्ति। तत्र केचन ऋत्विजः भगवन्तम् आह्वयन्ते। यज्ञकुण्डे च हविः तस्मै भगवते समर्पयन्ते। अन्ये ये जनाः सदस्याः केवलं यज्ञं द्रष्टुमेव शक्नुवन्ति, तेषामपि यज्ञस्य दर्शनमेव महापूजा भगवत्कृता भवति। अपरे तु केचन ज्ञानयज्ञेन भगवन्तं तोषयितुम् इच्छन्ति। केचन भगवद्विषये प्रवदन्ति, अन्ये केचन शृण्वन्ति। प्रवदन्ति इत्येतत् शृण्वन्ति इत्येतदपि च सर्वेषाम् अस्माकम् अस्य समस्तस्य प्रपञ्चस्य भाग्यमेव। अस्यैव भाग्यस्य सम्पादनार्थं प्रयतेत मतिमान्, न तु अन्यस्य कस्यचित् लौकिकस्य भाग्यस्य पृष्ठतः गच्छेत्। न तत् लौकिकं भाग्यं महाभाग्यमिति अवगच्छेच्च इत्युपदिशति पुराणकर्ता।